तेजस्तत् ब्राह्मम् अतस्त्वं ब्रह्मासि त्वदीय इन्द्रियाणि मनो बुद्धिरिति त्वयि विषय इति समिधो जुहोमि अहमित्याज्यं जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ॐ शान्ति शान्ति शान्तिः त्वम् प्रत्यक्षं ब्रह्मासि त्वदीय इन्द्रियाणि मनोबुद्धिरिति सप्त जिह्वाः त्वयि विषय इति समिधो जुहोमि अहमित्याज्यम् जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ॐ शान्ति, शान्ति शान्ति शा अग्ने तव यत्तेजस्तद्ब्राह्मम् अतस्त्वं प्रत्यक्षं ब्रह्मासि त्वदीय इन्द्रियाणि मनोबुद्धिरिति त्वई विषय इति समिधो जुहोमि अहमित्याज्यम् जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ओ शान्ति शान्ति शान्तिः तस्त्वम् प्रत्यक्षम् ब्रह्मासि त्वदीय इन्द्रियाणि मनोबुद्धिरिति सप्त जिह्वाः त्वयि विषय इति समिधो जुहोमि अहमित्याज्यं जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छस्व ओ शान्ति शान्ति शान्तिः शान्ति ्राह्मम् अतस्त्वम् प्रत्यक्षम् ब्रह्मासि त्वदीय इन्द्रियाणि मनो बुद्धिरिदि सप्त जिह्वायि विषय इति समिधो जुहोमि अहमित्याज्यं जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ॐ शा शान्ति शान्तिः अग्नितवयत्तेजस्तत् ब्राह्मम् अतस्त्वम् प्रत्यक्षम् ब्रह्मासि त्वदीय इन्द्रियाणि बुद्धिरिदि सप्त जिह्वाः त्वयि विषय इति समिधो जुहोमि अहमित्याज्यं जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ॐ शान्ति शान्ति शान्तिः अतस्त्वं प्रत्यक्षं ब्रह्मासि त्वदीय इन्द्रियाणि मनोबुद्धिरिति सप्तजिह्वायि विषय इति समिधो जुहोमि अहमित्याज्यम् जुहोमि त्वं न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छस्वा शान्ति, शान्ति शान्ति शा अग्ने तव यत्तेजस्तत् ब्राह्मम् अतस्त्वं प्रत्यक्षं ब्रह्मासि त्वदीय इन्द्रियाणि मनोबुद्धिरिति त्वयि विषय इति समिधो जुहोमि अहमित्याज्यम् जुहोमि त्वम् न प्रसीद प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ओ शान्ति शान्ति शान्तिः ॐ अग्ने तव यत्तेजस्तद्ब्राह्मम् अधस्त्वं प्रत्यक्षं ब्रह्मासि त्वदीया इन्द्रियाणि मनोबुद्धिरिति सप्तजिह्वाः त्वयि विषया इति समिधो जुहोमि अहमित्याज्यं जुहोमि त्वं नः प्रसीद श्रेयश्च प्रेयश्च प्रयच्छ स्वाहा ॐ शान्ति शान्ति शान्तिः

दा नि त भनिद भ बाबालाई बरानी दादी छ निजा नै जान्छ त्यहाँनिर निरि चाहिँ नि दाज नि त भनेर भ बाबाकोलाई भरानी दादी छ निजा नि जान्छ त्यहाँनिर चाहिँ धीरि छ नि